श्रीमद्भगवद्गीतै नवमो अध्यायः 26 श्लोकम्। पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छते ततकं भक्ति उपकृतम् अश्नामि प्रयतात्मनः यत्करोषि यदश्नासि यज्जुकोषि तदाशयत् यत् तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणं शुभाशुभबलैरेवं मोक्षसे कर्मबन्धनैः संन्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोघं सर्वभूतेषु न मे देवेष्योऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते देशचाप्यकम् अभिचेत् सुदूराचारो भजते मामनन्यभाक् साधुरेव समन्धव्यः सम्यक् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा शश्वच्छान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्ररक्ष्यति मां हि पार्थ व्यपाश्रित्य येभ्येषु भावयोनयः स्त्रियो वैश्यास्तथा शूद्राः तेभि यान्ति परां गतिं किं पुनर्ब्रह्मणा पुण्या भक्ता राजर्षयस्तथा अनित्यमशुकं लोकमिमं प्राप्य भजस्व मां मन्मना भव मद्भक्तो मत्याजी मां नमस्कुरु मामे वैशसि युक्तैव वैव आत्मानं मत्परायणः। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्ययोगो नाम नवमोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।